सुबन्तं पदं तत्र विभक्तयः कारकादिकञ्च। पदं सुबन्तं तिङन्तं चेति द्विविधं भवति। दशसु लकारेषु पुरुषवचनभेदेन यानि रूपाणि धातूनां सम्भवन्ति तान्येव तिङन्तपदानि उच्यन्ते। सप्तसु विभक्तिषु त्रिषु वचनेषु च प्रातिपदिकानां यानि रूपाणि भवन्ति तान्येव सुबन्तरूपाणि निर्दिश्यन्ते। कृदन्तानि तद्धितान्तानि समस्तानि चेति बहुविधानि प्रातिपदिकानि निष्पाद्यन्ते। अपि च यः कोऽपि सार्थकः शब्दः सुप्रत्यययोग्यश्चेत् प्रातिपदिकं भवति। लिङ्गदृष्ट्या नियतलिङ्गकानि अनियतलिङ्गकानि अथवा विशेष्यनिघ्नानि चेति प्रातिपदिकानि द्वेधा विभज्यन्ते। एतेभ्यः सर्वेभ्योऽपि प्रातिपदिकेभ्यः सुबन्तपदानि क्रियन्ते। विभक्तयः अथवा सुप्रत्ययाः। पाणिनीयाः वैयाकरणाः प्रायेण सुप्रत्ययान् विभक्तिसंज्ञया निर्दिशन्ति। प्रथमा, द्वितीया, तृतीया, चतुर्थी, पंचमी, षष्ठी, सप्तमी चेति सप्तविभक्तयः प्रथन्ते। प्रथमादयः सप्त अपि विभक्तयः पुनः एकवचनं, द्विवचनं, बहुवचनं चेति त्रिविधाः सन्ति। एवञ्च 21 विभक्तिप्रत्ययाः भवन्ति। येषु आद्यो विभक्तिप्रत्ययो भवति सु, अन्तिमश्च भवति सुप्। अतः आदिरन्त्येन सहेता इति संज्ञासूत्रम् आश्रित्य वैयाकरणैः येषाम् 21 विभक्तिप्रत्ययानां संज्ञा क्रियते सुप् इति। 21 विभक्तिप्रत्ययाः अथवा सुप्रत्ययाः। सु औ जस्, अम् औट् शस्, टा भ्यां भिस्, ङे भ्यां भ्यस्, ङसि भ्यां भ्यस्, ङस् ओस् आम्, ङि ओस् सुप्। विभक्ति प्रसंगे प्रातिपदिकानाम् अन्तिमाक्षरं लिङ्गञ्च किमर्थं ज्ञेयम्? शब्दानाम् 21 विभक्तिषु बहुधा रूपाणि सम्भवन्ति। विभक्तिः समाना अस्ति चेदपि तदन्तं रूपं तु सर्वेषां शब्दानाम् एकविधमेव न भवति। विभक्त्यन्तं शब्दरूपं मूलशब्दस्य अथवा प्रातिपदिकस्य अन्तिमाक्षरं लिङ्गञ्च निमित्तीकृत्य भिद्यते। यथा तत् इति प्रातिपदिकस्य पुल्लिङ्गे सुप्रत्ययान्तं रूपं भवति सः इति, किन्तु तस्यैव प्रातिपदिकस्य स्त्रीलिङ्गे सुप्रत्ययान्तं रूपं भवति सा इति। तस्यैव प्रातिपदिकस्य पुनः क्लीबलिङ्गे सुप्रत्ययान्तं रूपं तत् इत्येव स्यात्। एवं रीत्या पुल्लिङ्गस्य राम इति अकारान्तस्य प्रातिपदिकस्य औ प्रत्ययान्तं रूपं भवति रामौ इति, किन्तु पुल्लिङ्गस्यैव कवि इति इकारान्तस्य प्रातिपदिकस्य औ प्रत्ययान्तं रूपं कवी इति स्यात्। नपुंसकलिङ्गस्य वारि इति इकारान्तस्य प्रातिपदिकस्य औ प्रत्ययान्तं रूपं वारिणी इति भवति, परन्तु स्त्रीलिङ्गस्य मति इति इकारान्तस्यैव प्रातिपदिकस्य औ प्रत्ययान्तं रूपं मती इति भवेत्। अतः प्रातिपदिकस्य लिङ्गम् अन्तिमम् अक्षरञ्च ज्ञात्वा तत्र तत्र विभक्तौ तस्य शब्दस्य रूपाणि
कथं भवेयुरिति अस्माभिः पृथक् अवगन्तव्यम्। प्रातिपदिकानां लिङ्गं कथं ज्ञायते? प्रातिपदिकस्य अन्तिमम् अक्षरं किमिति साक्षात् अवगम्यते चेदपि तस्य लिङ्गं कथं ज्ञायते इति भवति शङ्का। अत्र समाधीयते। प्रातिपदिकस्य अर्थः यथा तथैव तस्य लिङ्गमपि पृथक् अवगन्तव्यो भवति कोशादिभ्यः। शिष्टप्रयोगादिकं परीक्ष्य हि प्रातिपदिकस्य लिङ्गं कोशादिषु निश्चितं वर्तते। केषाञ्चित् प्रातिपदिकानां लिङ्गं निश्चितमस्ति, केषाञ्चित् पुनः विशेष्यपदस्य यत् लिङ्गं तदेव लिङ्गं बोद्धव्यम्। ईदृशाः शब्दाः विशेष्यनिघ्नाः इति कथ्यन्ते। अमरकोशादिषु ग्रन्थेषु विशेष्यनिघ्नाः शब्दाः सङ्गृहीताः वर्तन्ते। विभक्तिप्रयोगबोधकानि पद्यानि। रामो राजमणिः सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमूः, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे, हे राम मामुद्धर। अस्मिन् पद्ये रामशब्दस्य सर्वास्वपि विभक्तिषु एकवचने यानि रूपाणि सन्ति तानि सर्वाण्यपि प्रयुक्तानि वर्तन्ते। अकारान्तस्य पुल्लिङ्गस्य राम इति शब्दस्य रूपाणि: रामः, रामौ, रामाः, रामं, रामौ, रामान्, रामेण, रामाभ्यां, रामैः, रामाय, रामाभ्यां, रामेभ्यः, रामात्, रामाभ्यां, रामेभ्यः, रामस्य, रामयोः, रामाणां, रामे, रामयोः, रामेषु, हे राम, हे रामौ, हे रामाः। अत्र पद्ये इमानि वाक्यानि भवन्ति: राजमणिः रामः सदा विजयते, रमेशं रामम् अहं भजे, रामेण निशाचरचमूः अभिहता, तस्मै रामाय नमः। रामात् परतरं परायणं नास्ति, अहं रामस्य दासः अस्मि। रामे मे चित्तलयः सदा भवतु, हे राम मां त्वम् उद्धर। अथ अन्यत् पद्यम्: श्रीरामः शरणं समस्तजगतां, रामं विना का गतिः। रामेण प्रतिहन्यते कलिमलं, रामाय कार्यं नमः। रामात् त्रस्यति कालभीमभुजगो, रामस्य सर्वं वशे। रामे भक्तिरखण्डिता भवतु मे, रामत्वमेवाश्रयः। अस्मिन्नपि पद्ये रामशब्दस्य सर्वास्वपि विभक्तिषु एकवचने यानि रूपाणि भवन्ति तानि प्रयुक्तानि वर्तन्ते। अत्र पद्ये इमानि वाक्यानि भवन्ति: श्रीरामः समस्तजगतां शरणम् अस्ति, रामं विना का गतिः अस्ति, रामेण कलिमलं प्रतिहन्यते, रामाय नमः कार्यं, रामात् कालभीमभुजगः त्रस्यति, रामस्य वशे सर्वम् अस्ति, रामे अखण्डिता भक्तिः मे भवतु,
हे राम त्वमेव आश्रयः असि। अथ अपरं पद्यम्। कृष्णो रक्षतु मे जगत्त्रयगुरुः कृष्णं नमस्याम्यहम्। कृष्णेनामरशत्रवो विनिहताः कृष्णाय तुभ्यं नमः। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहं। कृष्णे तिष्ठति विश्वमेतदखिलं। हे कृष्ण संरक्ष माम्। श्लोकेऽस्मिन् कृष्णशब्दस्य सर्वास्वपि विभक्तिषु एकवचने यानि रूपाणि भवन्ति तानि क्रमशः प्रयुक्तानि। अकारान्तस्य पुल्लिङ्गस्य कृष्ण इति शब्दस्य रूपाणि। कृष्णः कृष्णौ कृष्णाः, कृष्णं कृष्णौ कृष्णान्, कृष्णेन कृष्णाभ्यां कृष्णैः, कृष्णाय कृष्णाभ्यां कृष्णेभ्यः, कृष्णात् कृष्णाभ्यां कृष्णेभ्यः, कृष्णस्य कृष्णयोः कृष्णानां, कृष्णे कृष्णयोः कृष्णेषु। हे कृष्ण, हे कृष्णौ, हे कृष्णाः। अस्मिन् श्लोके इमानि वाक्यानि वर्तन्ते। जगत्त्रयगुरुः कृष्णः नः रक्षतु। कृष्णम् अहं नमस्यामि। कृष्णेन अमरशत्रवः विनिहताः तस्मै कृष्णाय नमः अथवा तुभ्यं कृष्णाय नमः। इदं जगत् कृष्णात् एव समुत्थितं। कृष्णस्य अहं दासः अस्मि। एतत् अखिलं विश्वं कृष्णे तिष्ठति। हे कृष्ण मां संरक्ष। अथ अपरं पद्यम्। गुरुरेव गतिर्गुरुमेव भजे। गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः। मतिरस्ति गुरौ मम पाहि गुरो। अस्मिन् पद्ये गुरुशब्दस्य सर्वास्वपि विभक्तिषु एकवचने यानि रूपाणि भवन्ति तानि क्रमशः प्रयुक्तानि। उकारान्तस्य पुल्लिङ्गस्य गुरु इति शब्दस्य रूपाणि। गुरुः गुरू गुरवः, गुरुं गुरू गुरून्, गुरुणा गुरुभ्यां गुरुभिः, गुरवे गुरुभ्यां गुरुभ्यः, गुरोः गुरुभ्यां गुरुभ्यः, गुरोः गुर्वोः गुरूणां, गुरौ गुर्वोः गुरुषु। हे गुरो, हे गुरु, हे गुरवः। अत्र पद्ये इमानि वाक्यानि सन्ति। गुरुः एव गतिः अस्ति। गुरुम् एव अहं भजे। गुरुणा सह एव अहम् अस्मि। गुरवे नमः। गुरोः परमं न अस्ति। गुरोः शिशुः अहमस्मि। गुरौ मम मतिः अस्ति। हे गुरो त्वं मां पाहि। विभक्तीनां प्रसिद्धाः अर्थाः। आसां प्रथमादीनां सप्तम्यन्तानां विभक्तीनां प्रसिद्धान् अर्थान् अथ पश्यामः। प्रथमा विभक्तिः प्रातिपदिकार्थादिमात्रं बोधयति अथवा प्रथमा विभक्तिः तिङन्तपदेन अभिहितं कारकं निर्दिशति। द्वितीया विभक्तिः अनभिहितं कर्मकारकं
बोधयति। तृतीया विभक्तिः अनभिहितकर्तृकारकं वा करणकारकं वा बोधयति। चतुर्थी विभक्तिः संप्रदानकारकं, पंचमी विभक्तिः अपादानकारकं, षष्ठी विभक्तिः यङ्कमपि सम्बन्धं, सप्तमी विभक्तिः अधिकरणकारकञ्च बोधयति। कस्मात् शब्दात् का विभक्तिः स्यात्? कस्मात् शब्दात् का विभक्तिः भवतीत्यत्र वक्तुः इच्छा एव मुख्यं निमित्तम्। वक्ता कमर्थं बोधयितुमिच्छति इत्येतत् आश्रित्य शब्दाद् विभक्तिः उत्पद्यते। विवक्षानुसारं शब्दाद् विभक्त्युत्पत्तिप्रसंगे अस्माभिः कारकनियमाः उपपदनियमाश्च विशेषतः स्मरणीयाः भवन्ति। शब्दः क्रियया सह यं सम्बन्धं भजते स सम्बन्धः कारकसम्बन्धः इत्युच्यते। शब्दः अन्येन उपस्थितेन केनचित् विशिष्टशब्देन सह यं सम्बन्धं भजते स सम्बन्धः उपपदसम्बन्धः इति कथ्यते। शब्दस्य विवक्षया सञ्जातं कारकसम्बन्धम् आश्रित्य उपपदसम्बन्धम् आश्रित्य च विभक्तयः सम्भवन्ति। अतएव विभक्तयः द्वेधा विभज्यन्ते, कारकविभक्तिः इति उपपदविभक्तिः इति च। उपपदविभक्तेरपि कारकविभक्तिः बलीयसी भवति इत्यस्ति व्याकरणनियमः। एवञ्च संस्कृतवाक्ये शब्दानां विभक्तिं दृष्ट्वा तत्र कारकार्थे सा विभक्तिः सञ्जाता वा उत कस्यचन उपपदस्य कारणात् सा विभक्तिः आगता वा इति अस्माभिः विचारणीयम्। विभक्तीनां पूर्वोक्ताः प्रसिद्धाः अर्थाः प्रायेण कारकसम्बन्धमाश्रित्य प्रदर्शिताः सन्ति। उपपदानि आश्रित्य याः विभक्तयः शब्देभ्यः समुत्पद्यन्ते ताः व्याकरणनियमैः ज्ञातव्याः भवन्ति। कारकाणि। कारकविभक्तीनाम् अवगमनाय आदौ कारकाणि कानि इति ज्ञेयम्। क्रियायाः निर्वर्तकानि एव कारकाणि उच्यन्ते। यथा रामः वनं गच्छति इति वाक्ये रामः वनञ्च गमनमिति क्रियायाः द्वे निर्वर्तके भवतः। अत्र या गमनक्रिया बुध्यते सा रामेण वनेन च सम्बद्धा वर्तते। अत्र बुध्यमाना गमनक्रिया रामं वनञ्च आश्रित्य उत्पद्यते। अतः रामः वनञ्च गमनक्रियायाः द्वे कारके भवतः। अस्याः क्रियायाः अन्यानि अपि कारकाणि भवितुमर्हन्ति। यथा रामः वनं पादाभ्याम् अयोध्यायाः गच्छति इति। अत्र वाक्ये रामः वनं पादौ अयोध्या इत्येतानि गमनक्रियायाः कारकाणि सन्ति। अत्र वाक्ये रामः इत्यत्र प्रथमा विभक्तिः, वनम् इत्यत्र द्वितीया, पादाभ्याम् इत्यत्र तृतीया, अयोध्यायाः इत्यत्र पंचमी विभक्तिश्च वर्तते। षट् कारकाणि। पाणिनीयव्याकरणानुसारं कारकाणि षट् सन्ति। तानि यथा कर्ता, कर्म, करणं, संप्रदानम्, अपादानम्, अधिष्ठानं चेति। कारकसंग्राहकः श्लोकः। कर्ता कर्म च करणं संप्रदानं तथैव च अपादानाधिकरणे इत्याहुः कारकाणि षट्।
राजा स्वर्णं स्वहस्तेन विप्राय कोशात् काश्यां ददाति इति वाक्ये राजा इति कर्तृकारकं, स्वर्णमिति कर्म, स्वहस्तेन इति करणं, विप्राय इति संप्रदानं, कोशात् इति अपादानं, काश्याम् इति अधिकरणम्। विभक्तिभ्यः कारकाणां भेदः। केचन अध्येतारः आदौ विभक्तीनां कारकाणाञ्च भेदं यथायथम् अवगन्तुं न पारयन्ति। अतः स भेदः अत्र संक्षिप्यते। कारकाणि अर्थकोटौ अन्तर्भवन्ति, विभक्तयस्तु शब्दकोटौ वर्तन्ते। अर्थबोधनाय वक्ता कारकाणि मनसा विनिश्चित्य कारकवाचकैः प्रातिपदिकैः विभक्तीः योजयति। एवञ्च कारकाणि वक्ता स्वस्य विवक्षानुसारं निश्चिनोति। कारकेषु निश्चितेषु तद्वाचकशब्दैः काः विभक्तयः प्रयोक्तव्याः इत्येतत् व्याकरणेन नियम्यते। एवञ्च विभक्तिश्रवणेन बोध्याः केचन अर्थाः भवन्ति कारकाणि इति सिद्ध्यति। कारकविभक्तयः। मुख्यक्रियापदस्य कर्तृकारकं निर्देष्टुं प्रयुज्यमाना विभक्तिः। मुख्यक्रियापदस्य कर्तृकारकं निर्देष्टुं वयं प्रथमा विभक्तिं वा तृतीया विभक्तिं वा प्रयुञ्ज्महे। मुख्यक्रियापदं यदा कर्तरिप्रयोगे वर्तते तदा कर्तृकारकवाचकं पदं प्रथमा विभक्त्यन्तं भवति। मुख्यक्रियापदं यदा कर्मणि प्रयोगे वर्तते तदा कर्तृकारकबोधकं पदं तृतीया विभक्त्यन्तं स्यात्। यथा अहं देवं प्रणमामि अथवा मया देवः प्रणम्यते इति। अत्र द्वयोरपि वाक्ययोः अस्मत् इति प्रातिपदिकम् एव कर्तृकारकं निर्दिशति। अहं देवं प्रणमामि इति वाक्ये मुख्यक्रियापदं कर्तरिप्रयोगे वर्तते। अतः कर्तृकारकबोधकस्य अस्मत् शब्दस्य प्रथमा विभक्तौ यद्रूपं तत् प्रयुक्तम्। मया देवः प्रणम्यते इति वाक्ये तिङन्तपदं कर्मणि प्रयोगे वर्तते। अतः कर्तृकारकबोधकस्य अस्मत् शब्दस्य तृतीया विभक्तौ यद्रूपं तत् प्रयुक्तम्। मुख्यक्रियापदस्य कर्मकारकं निर्देष्टुं प्रयुज्यमाना विभक्तिः। मुख्यक्रियापदस्य कर्मकारकं निर्देष्टुं वयं प्रथमा विभक्तिं वा द्वितीया विभक्तिं वा प्रयुञ्ज्महे। मुख्यक्रियापदं यदा कर्मणि प्रयोगे वर्तते तदा कर्मकारकवाचकं पदं प्रथमा विभक्त्यन्तं भवति। मुख्यक्रियापदं यदा कर्तरिप्रयोगे वर्तते तदा कर्मकारकबोधकं पदं द्वितीया विभक्त्यन्तं भवेत्। यथा भगवान् त्वां रक्षति अथवा भगवता त्वं रक्ष्यसे इति। अत्र द्वयोरपि वाक्ययोः युष्मत् इति प्रातिपदिकम् एव कर्मकारकं निर्दिशति। भगवान् त्वां रक्षति इति वाक्ये तिङन्तपदं कर्तरिप्रयोगे वर्तते। अतः कर्मकारकवाचकस्य युष्मच्छब्दस्य द्वितीया विभक्तौ यद्रूपम् एकवचने च यद्रूपं त्वां तत् प्रयुक्तम्। भगवता त्वं रक्ष्यसे इति वाक्ये
मुख्यक्रियापदं कर्मणि प्रयोगे वर्तते। अतः कर्मकारकवाचकस्य युष्मच्छब्दस्य प्रथमाविभक्तौ एकवचने यद्रूपं त्वं तत् प्रयुक्तम्। करणकारकं बोधयितुं प्रयुज्यमाना विभक्तिः। करणकारकं बोधयितुं वयं तृतीया विभक्तेः प्रयोगं कुर्मः। यथा भक्तः मन्त्रं मनसा जपति अथवा भक्तेन मन्त्रः मनसा जप्यते इति। अनयोः वाक्ययोः मनस् इति प्रातिपदिकं जपक्रियायाः करणं बोधयति। अतः प्रातिपदिकस्य तस्य तृतीया विभक्तौ यद्रूपं तत् अत्र वाक्ये प्रयुक्तम्। संप्रदानकारकं बोधयितुं प्रयुज्यमाना विभक्तिः। संप्रदानकारकं बोधयितुं वयं चतुर्थी विभक्तेः प्रयोगं कुर्मः। यथा त्वं ग्रन्थं मह्यं देहि अथवा त्वया ग्रन्थः मह्यं दीयताम् इति। अत्र द्वयोरपि वाक्ययोः अस्मच्छब्देन दानक्रियायाः संप्रदानकारकम् उच्यते। अतः अस्मद् इति प्रातिपदिकस्य चतुर्थी विभक्तौ यद्रूपं तत् प्रयुक्तम्। अपादानकारकं बोधयितुं प्रयुज्यमाना विभक्तिः। अपादानकारकं बोधयितुं वयं पंचमी विभक्तेः प्रयोगं कुर्मः। यथा भगीरथः स्वर्गात् गंगाम् आनयति अथवा भगीरथेन स्वर्गात् गंगा आनीयते इति। अत्र वाक्ययोः स्वर्ग इति प्रातिपदिकेन आनयनक्रियायाः अपादानकारकं बोध्यते। अतः अपादानकारकवाचकस्य स्वर्ग इति शब्दस्य पंचम्यां विभक्तौ यद्रूपं तत् प्रयुक्तम्। अधिकरणकारकं बोधयितुं प्रयुज्यमाना विभक्तिः। अधिकरणकारकं बोधयितुं वयं सप्तमी विभक्तेः प्रयोगं कुर्मः। यथा ते गुरुकुले विद्याम् अभ्यस्यन्ति अथवा तैः गुरुकुले विद्या अभ्यस्यते इति। अनयोः वाक्ययोः गुरुकुल इति प्रातिपदिकेन अभ्यसनक्रियायाः अधिकरणकारकं बोध्यते। अतः तस्मात् शब्दात् सप्तमी विभक्तिः प्रयुक्ता। उपपदविभक्तयः। उपपदेन सह सम्बन्धं निमित्तीकृत्यापि शब्दाद् विभक्तिः उत्पद्यते इति पूर्वमुक्तम्। यथा केनचित् शब्देन सह विना इत्यस्य प्रयोगे कृते तस्मात् शब्दात् द्वितीया वा तृतीया वा पंचमी वा विभक्तिः कर्तव्या इति नियमो वर्तते। ततश्च रामं विना, रामेण विना, रामाद् विना इत्यादयः प्रयोगाः सम्भवन्ति। एवं रीत्या सह इत्यस्य प्रयोगे कृते तृतीया विभक्तिः कर्तव्या भवति। ततश्च रामेण सह, सीतया सह इत्यादि प्रयोगाः भवन्ति। वयम् अग्रे उपपदविभक्तीनां विषये विशेषतो विचारयिष्यामः।